अथ देवी चतुष्षष्ट्युपचारपूजास्तोत्रम्। उषसि मागधमङ्गलगायनैः झटिति जागृहि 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 अतिकृपार्द्रकटाक्षनिरीक्षणैः जगदिदं जगदम्ब सुखीकुरु। कनकमयवितर्दिशोभमानं दिशि दिशि पूर्णसुवर्णकुम्भयुक्तं मणिमयमण्टपमध्यमे हि मातः मयि कृपयाशु समर्चनं ग्रहीतुम्। कनककलशशोभमानशीर्षं जलधरलम्बिसमुल्लसत्पताकं भगवति तव सन्निवासहेतोः मणिमयमन्दिरमेतदर्पयामि। तपनीयमयी सुतूलिका कमनीया मृदुलोत्तरच्छदा नवरत्नविभूषिता मया शिबिकेयं जगदम्ब तेऽर्पिता। कनकमयवितर्दिस्थापिते तूलिकाढ्ये विविधकुसुमकीर्णे कोटिबालार्कवर्णे भगवति रमणीये रत्नसिंहासनेऽस्मिन् उपविशपदयुग्मं हेमपीठे निधाय। मणिमौक्तिकनिर्मितं महान्तं कनकस्तम्भचतुष्टयेन युक्तं कमनीयतमं भवानि तुभ्यं नवमुल्लोचमहं समर्पयामि। दूर्वया सरसिजान्वितविष्णुक्रान्तया च सहितं कुसुमाढ्यं पद्मयुगसदृशे पदयुग्मे पाद्यमेतदुररीकुरु मातः। गन्धपुष्पयवसर्षपदूर्वासंयुतं तिलकुशाक्षतमिश्रं हेमपात्रनिहितं सहरत्नैः अर्घ्यमेतदुररीकुरु मातः। जलजद्युतिनाकरेण जातीफलतक्कोललवङ्गगन्धयुक्तैः अमृतैः अमृतैरिवादिशीतैः भगवत्याचमनं विधीयताम्। निहितं कनकस्य सम्पुटे पिहितं रत्नपिधानकेन यत् तदिदं जगदम्ब तेऽर्पितं मधुपर्कं जननि प्रगृह्यताम्। एतच्चम्पकतैलबम्बविविधैः पुष्पैर्मुहुर्वासितं न्यस्तं रत्नमये सुवर्णचषके भृङ्गैर्भ्रमद्भिर्वृतम्। सानन्दं सुरसुन्दरीभिरभितो हस्तैर्हृतं ते मया केशेषु भ्रमरभ्रमेषु सकलेष्वङ्गेषु चालिप्यते। मातः कुङ्कुमपङ्कनिर्मितमिदं देहे तवोद्वर्तनं भक्त्याहं कलयामि हेमरजसा सम्मिश्रितं केसरैः। केशानामलकैर्विशोध्य विशदान् कस्तूरिकोदञ्चितैः स्नानन्ते नवरत्नकुम्भसहितैः संवासि